श्री महालक्ष्मी कवचम्। अस्य श्री महालक्ष्मी कवच मन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, महालक्ष्मीर्देवता, महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच। समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्री गुरुरुवाच। लक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच। शिरो मे विष्णुपत्नी च ललाटं मृतोद्भवा, चक्षुषीषु विशालाक्षी श्रवणे सागराम्बुजा, घ्राणं पातु वरारोहा जिह्वा मामार्यरूपिणी, मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी, स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी, बाहु दो द्रवणी पातु करो हरिवराङ्गना, वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी, कुक्षिं च वैष्णवी पातु नाभिं भुवनमात्रका, कटिं च पातु वाराही शक्तिनी देवदेवता, उरु नारायणी पातु जानुनी चन्द्रसोदरी, इन्दिरा पातु जङ्गे मे पादो भक्त नमस्कृता, नखान तेजस्वनी पातु सर्वाङ्गं करुणामयी, ब्रह्मणालोकरक्षार्थं निर्मितं कवचं श्रियः। ये पठन्ति महात्मास्ते च धन्या जगत्प्रिये, कवचेनावृताङ्गानां जनानां जयदा सदा। मातेव सर्वसुखदा भव त्वममेश्वरी, भूयः सिद्धिं वाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नाम मन्त्र्य स्मरन्, नामत्रयमिदं जपत्वा स याति परमां श्रियं। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्री गुरुरुवाच। लक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच। शिरो मे विष्णुपत्नी च ललाटं मृतोद्भवा, चक्षुषीषु विशालाक्षी श्रवणे सागराम्बुजा, घ्राणं पातु वरारोहा जिह्वा मामार्यरूपिणी, मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी, स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी, बाहु दो द्रवणी पातु करो हरिवराङ्गना, वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी, कुक्षिं च वैष्णवी पातु नाभिं भुवनमात्रका, कटिं च पातु वाराही शक्तिनी देवदेवता, उरु नारायणी पातु जानुनी चन्द्रसोदरी, इन्दिरा पातु जङ्गे मे पादो भक्त नमस्कृता, नखान तेजस्वनी पातु सर्वाङ्गं करुणामयी, ब्रह्मणालोकरक्षार्थं निर्मितं कवचं श्रियः। ये पठन्ति महात्मास्ते च धन्या जगत्प्रिये, कवचेनावृताङ्गानां जनानां जयदा सदा। मातेव सर्वसुखदा भव त्वममेश्वरी, भूयः सिद्धिं वाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नाम मन्त्र्य स्मरन्, नामत्रयमिदं जपत्वा स याति परमां श्रियं। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्री गुरुरुवाच। लक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच। शिरो मे विष्णुपत्नी च ललाटं मृतोद्भवा, चक्षुषीषु विशालाक्षी श्रवणे सागराम्बुजा, घ्राणं पातु वरारोहा जिह्वा मामार्यरूपिणी। मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी। स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी। बाहु दो द्रवणी पातु करो हरिवराङ्गना। वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी। कुक्षिं च वैष्णवी पातु नाभिं भुवनमात्रका। कटिं च पातु वाराही सक्थिनी देवदेवता। उरु नारायणी पातु जानुनी चन्द्रसोदरी। इन्दिरा पातु जङ्गे मे पादो भक्त नमस्कृता। नखान तेजस्वनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणालोकरक्षार्थं निर्मितं कवचं श्रियः। ये पठन्ति महात्मास्ते च धन्या जगत्प्रिये। कवचेनावृताङ्गानां जनानां जयदा सदा। मातेव सर्वसुखदा भव त्वममेश्वरी। भूयः सिद्धिं वाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नाम मन्त्र्य स्मरन्। नामत्रयमिदं जपत्वा स याति परमां श्रियं। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। समस्तकवचानां तु तेजस्वी कवचोत्तमम्। आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच लक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। 14 श्लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटं मृतोद्भवा। चक्षुषीषु विशालाक्षी श्रवणे सागराम्बुजा। घ्राणं पातु वरारोहा जिह्वा मामार्यरूपिणी। मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी। स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी। बाहु दो द्रवणी पातु करो हरिवराङ्गना। वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी। कुक्षिं च वैष्णवी पातु नाभिं भुवनमात्रका। कटिं च पातु वाराही सक्थिनी देवदेवता। उरु नारायणी पातु जानुनी चन्द्रसोदरी। इन्दिरा पातु जङ्गे मे पादो भक्त नमस्कृता। नखान तेजस्वनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणालोकरक्षार्थं निर्मितं कवचं श्रियः। ये पठन्ति महात्मास्ते च धन्या जगत्प्रिये। कवचेनावृताङ्गानां जनानां जयदा सदा। मातेव सर्वसुखदा भव त्वममेश्वरी। भूयः सिद्धिं वाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नाम मन्त्र्य स्मरन्। नामत्रयमिदं जपत्वा स याति परमां श्रियं। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। समस्तकवचानां तु तेजस्वी कवचोत्तमम्। आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच लक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। 14 श्लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटं मृतोद्भवा। चक्षुषीषु विशालाक्षी श्रवणे सागराम्बुजा। घ्राणं पातु वरारोहा जिह्वा मामार्यरूपिणी। मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी। स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी। बाहु दो द्रवणी पातु करो हरिवराङ्गना। वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी। कुक्षिं च वैष्णवी पातु नाभिं भुवनमात्रका। कटिं च पातु वाराही सक्थिनी देवदेवता। उरु नारायणी पातु जानुनी चन्द्रसोदरी। इन्दिरा पातु जङ्गे मे पादो भक्त नमस्कृता। नखान तेजस्वनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणालोकरक्षार्थं निर्मितं कवचं श्रियः। ये पठन्ति महात्मास्ते च धन्या जगत्प्रिये। कवचेनावृताङ्गानां जनानां जयदा सदा। मातेव सर्वसुखदा भव त्वममेश्वरी। भूयः सिद्धिं वाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नाम मन्त्र्य स्मरन्। नामत्रयमिदं जपत्वा स याति परमां श्रियम्। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। समस्तकवचानां तु तेजस्वी कवचोत्तमम्। आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच। लक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। 14 श्लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच। शिरो मे विष्णुपत्नी च ललाटं मृतोद्भवा। चक्षुषीषु विशालाक्षी श्रवणे सागराम्बुजा। घ्राणं पातु वरारोहा जिह्वा मामार्यरूपिणी। मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी। स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी। बाहु दो द्रवणी पातु करो हरिवराङ्गना। वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी। कुक्षिं च वैष्णवी पातु नाभिं भुवनमात्रका। कटिं च पातु वाराही शक्तिनी देवदेवता। उरु नारायणी पातु जानुनी चन्द्रसोदरी। इन्दिरा पातु जङ्गे मे पादो भक्त नमस्कृता। नखान तेजस्वनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणालोकरक्षार्थं निर्मितं कवचं श्रियः। ये पठन्ति महात्मास्ते च धन्या जगत्प्रिये। कवचेनावृताङ्गानां जनानां जयदा सदा। मातेव सर्वसुखदा भव त्वममेश्वरी। भूयः सिद्धिं वाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नाम मन्त्र्य स्मरन्। नामत्रयमिदं जपत्वा स याति परमां श्रियम्। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। समस्तकवचानां तु तेजस्वी कवचोत्तमम्। आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच। लक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। 14 श्लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच। शिरो मे विष्णुपत्नी च ललाटं मृतोद्भवा। चक्षुषीषु विशालाक्षी श्रवणे सागराम्बुजा। घ्राणं पातु वरारोहा जिह्वा मामार्यरूपिणी। मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी। स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी। बाहु दो द्रवणी पातु करो हरिवराङ्गना। वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी। कुक्षिं च वैष्णवी पातु नाभिं भुवनमात्रका। कटिं च पातु वाराही शक्तिनी देवदेवता। उरु नारायणी पातु जानुनी चन्द्रसोदरी। इन्दिरा पातु जङ्गे मे पादो भक्त नमस्कृता। नखान तेजस्वनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणालोकरक्षार्थं निर्मितं कवचं श्रियः। ये पठन्ति महात्मास्ते च धन्या जगत्प्रिये। कवचेनावृताङ्गानां जनानां जयदा सदा। मातेव सर्वसुखदा भव त्वममेश्वरी। भूयः सिद्धिं वाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नाम मन्त्र्य स्मरन्। नामत्रयमिदं जपत्वा स याति परमां श्रियम्। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। समस्तकवचानां तु तेजस्वी कवचोत्तमम्। आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच। लक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। 14 श्लोकेषु। रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटं मृतोद्भवा चक्षुषीषु विशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा मामार्यरूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी बाहु दो द्रवणी पातु करो हरिवराङ्गना वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमात्रका कटिं च पातु वाराही शक्तिनी देवदेवता उरु नारायणी पातु जानुनी चन्द्रसोदरी इंदिरा पातु जंगे में पादो भक्त नमस्कृता नखान तेजस्वनी पातु सर्वांगं करुणामयी ब्रह्मणालोक रक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मास्ते च धन्या जगत्प्रिये कवचेनावृतांगानां जनानां जयदा सदा। मातेव सर्वसुखदा भव त्वममेश्वरी भूयः सिद्धिं वाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नाम मन्त्र्य स्मरन् नामत्रयमिदं जपत्वा स याति परमां श्रियं। यः पठेत् च धर्मात्मा सर्वान् कामान् वाप्नुयात्। समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्री गुरुरुवाच लक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः 14 श्लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटं मृतोद्भवा चक्षुषीषु विशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा मामार्यरूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी बाहु दो द्रवणी पातु करो हरिवराङ्गना वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमात्रका कटिं च पातु वाराही शक्तिनी देवदेवता उरु नारायणी पातु जानुनी चन्द्रसोदरी इंदिरा पातु जंगे में पादो भक्त नमस्कृता नखान तेजस्वनी पातु सर्वांगं करुणामयी ब्रह्मणालोक रक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मास्ते च धन्या जगत्प्रिये कवचेनावृतांगानां जनानां जयदा सदा। मातेव सर्वसुखदा भव त्वममेश्वरी भूयः सिद्धिं वाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नाम मन्त्र्य स्मरन् नामत्रयमिदं जपत्वा स याति परमां श्रियं। यः पठेत् च धर्मात्मा सर्वान् कामान् वाप्नुयात्। समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्री गुरुरुवाच लक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः 14 श्लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटं मृतोद्भवा चक्षुषीषु विशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा मामार्यरूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी बाहु दो द्रवणी पातु करो हरिवराङ्गना वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमात्रका कटिं च पातु वाराही शक्तिनी देवदेवता उरु नारायणी पातु जानुनी चन्द्रसोदरी। इन्दिरा पातु जङ्गे मे पादो भक्त नमस्कृता। नखान तेजस्वनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणालोकरक्षार्थं निर्मितं कवचं श्रियः। ये पठन्ति महात्मास्ते च धन्या जगत्प्रिये। कवचेनावृताङ्गानां जनानां जयदा सदा। मातेव सर्वसुखदा भव त्वममेश्वरी। भूयः सिद्धिं वाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नाम मन्त्र्य स्मरन्। नामत्रयमिदं जपत्वा स याति परमां श्रियम्। यः पठेत् च धर्मात्मा सर्वान् कामान् वाप्नुयात्। समस्तकवचानां तु तेजस्वी कवचोत्तमम्। आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच। लक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। 14 श्लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच। शिरो मे विष्णुपत्नी च ललाटं मृतोद्भवा। चक्षुषीषु विशालाक्षी श्रवणे सागराम्बुजा। घ्राणं पातु वरारोहा जिह्वा मामार्यरूपिणी। मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी। स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी। बाहु दो द्रवणी पातु करो हरिवराङ्गना। वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी। कुक्षिं च वैष्णवी पातु नाभिं भुवनमात्रका। कटिं च पातु वाराही शक्तिनी देवदेवता। उरु नारायणी पातु जानुनी चन्द्रसोदरी। इन्दिरा पातु जङ्गे मे पादो भक्त नमस्कृता। नखान तेजस्वनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणालोकरक्षार्थं निर्मितं कवचं श्रियः। ये पठन्ति महात्मास्ते च धन्या जगत्प्रिये। कवचेनावृताङ्गानां जनानां जयदा सदा। मातेव सर्वसुखदा भव त्वममेश्वरी। भूयः सिद्धिं वाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नाम मन्त्र्य स्मरन्। नामत्रयमिदं जपत्वा स याति परमां श्रियम्। यः पठेत् च धर्मात्मा सर्वान् कामान् वाप्नुयात्। इति श्री ब्रह्मपुराणे इन्द्रोपदिष्टं श्रीमहालक्ष्मी कवचं सम्पूर्णम्।